नमस्ते रुद्रमन्यवौतोतैकवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवातनोरघोरा पापकाशिनि तया न सन्वासन्तमया गिरिसन्ता विचाकशी जामिकुं गिरिसन्तास्ते बिभ्रस्तवे शिवाङ्गिरिततां कुरु माहि घोषी पुरुकं जगत्ता शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिजगदैकघोषुमना असत्ता अद्यवोचदधिवक्ता प्रथमो दैव्यो विकक ऐष सर्वाण्यं वयं सर्वास जातु धान्यो धरासि असौ जस्ताम्रो अरुणौ तव ब्रूः सुमङ्गलः ये चैन गोरुद्रावितो दुःखश्रिता सहस्रशो वैखागुहे डयीमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्ज सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्चदन्वनसो वयोरात्नो जम्म जास्यते अस्तैकवः पराता भगवो बाणवां पुत अनेसन्नस्य जायिकवा पुरशनिखङ्गतिः जाते हेतर्मीडुस्तमस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमक्ष्मया परिभुज परिते धन्वनो हेतिर्स्मान् वृणतु विश्वतः। अथो जयकुदिस्तवारे अस्मन्निधेहि तं मा आवतत्यदस्त्वगोसहस्राक्षसते खुदे निशीर्जशल्यानां मुखा शिवो न सुमना भव। नमस्तायुधाय नातताय दिष्टभि उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्षन्तमुतमानौक्षितं वा मानो वधीः पितरं मोतमातरं मान प्रियास्तन्वोद्ररि ये मान आयुखि मानो गोकुमान् अश्वे कुरीरिखः मानो वीरानुद्रभामिनो वधीर्य विखमन्त सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जराय त्विकीमदे हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो भवशेते जगतां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यैवनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्त हेवारिष्कृताय उखदीनां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोकाय क्रन्दयते पतीनां पतये नमो नमः कसाय तया धावते सतनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निकङ्गिणे ककुवाय सेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निकङ्गिणै कुरिवते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिगागुषभ्यो वसनां पतये नमो नमो शिवभ्यो नक्तञ्चभ्यो विकृन्तानां पतये नमः नमः श्रीकिणे गिरिचराय कुलुञ्चानां पतये नमो नमः कुमुद्भ्यो धन्वाय विश्वो नमो नमः तन्वाभ्यः आयषद्भ्यो सद्भ्यो नमो नमो विसृजद्भ्यो विद्भ्यो नमो नमः स्वपद्भ्यो जागृद्भ्यो नमो नमः शयानेभ्य आसीनेभ्यो नमो नमस्तिभ्यो दावद्भ्यो नमो नमः सभाभ्यः सभापतिभ्यो नमो नमो स्वेभ्यो स्वपतिभ्यो नमो नमः आभ्यादिनीभ्यो विद्यन्तीभ्यो नमो नमः उगणाभ्यो अतिभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो व्रातेभ्यो व्रातपतिभ्यो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्यः सेनानिभ्यो नमो रथिभ्यो रथेभ्यो नमो नमः। क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जसेभ्यश्च वो नमो नमः स्वनिभ्यो मृगेभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय श्रीकण्ठाय च नमः कपर्दिने च विवृतकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविविष्टाय च नमो मीदुष्टमाय चेकुमते च नमो रस्वाय च वामनाय च बृहते च वरेकीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्राय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च शिव्याय च नमः ऊर्म्याय च अवस्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुधाय च नमः शोभ्याय च प्रतिसज्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः सुखेणाय च सुरथाय च नमः शूराय च ववेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निकङ्गिणे च कुदिमते च नमः तीक्ष्णे खवे चायुधि च नमः स्वायुधाय सुतन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च विद्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्ष्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रेवदाय च दूरेवदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः सख्याय च भेन्याय च नमः श्रीकतियाय च प्रवाज्याय च नमः किगुशीलाय च क्षयणाय च नमः कपर्दिने च पुरस्तये च नमः हिरण्याय च प्रपत्याय च नमो ब्रज्याय च गोष्ठ्याय च नमः स्थल्प्याय च गेज्याय च हृदयाय च निवेक्त्याय च नमः काट्याय च वरेष्ठ्याय च नमः सुख्याय च हर्त्याय च नमः पाकुशभ्याय च रहस्याय च नमो लोप्याय चोल्प्याय च नमः ऊर्प्याय च शूर्प्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः किदते च प्रकिदते च नमः वो नमो नमो किरिकेभ्यो देवानागोहृदयेभ्यो नमो विष्णुवत्केभ्यो विक्षिणत्केभ्यो नमः निर्यतेभ्यः द्रापे अन्धसस्पते दर्द्रनीललोहित आसां प्रजानामेकां पशूनां माभिर्मारुन्मोचन रुद्राय तवसे कपर्दिने क्षद्वीराय प्रभरामहे मतिः यथा समसद्युपदे चतुपदे विश्वं अस्मिन्नातुरं जाते रुद्र शिवा तनुः शिवा विश्वाहा बेखजी शिवार्तसे बेखजी तयानो मृढजीवसे परिणोर्दृशे त्रिवृणतु पर्त्वेक्षदुर्मतिरगायोः अवस्थिरामागावद्व्यस्तनुकमीडशोकायतनयाय मीडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्षायुधन्निधाय कृतिं वसानाचर पिनाकं हृदागहि विकीर्द्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुहेतयोन्यमस्वन्ताः सहस्राणि सहस्रशो भावोस्तवयेतय तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि रुद्रादिभूम्यं तेखाकुसहस्रयोजने वदन्तानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवादि तेखाकुसहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः श्रीकण्ठा दिवगोर्द्रापसृताः तेखाकुसहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः श्रीकण्ठा सर्वादक्षमाचराः तेखाकुसहस्रयोजने वदन्वानि तन्मसि जे वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः तेखाकुसहस्रयोजने वदन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः एकाकुसहस्रयोजने वदन्वानि तन्मसि जे पथां पतिरक्षयायिलभृदायुजुदः एकाकुसहस्रयोजने वदन्वानि तन्मसि। जे तीर्थानि प्रचरन्ति सकास्थानि खङ्गिणः तेखाकुशश्रेयो जनेव धर्म जेन्येखु विजयन्ति पात्रे कूतो जनान्न तेखाकुशश्रेयो जनेव धर्मान् ज एतावन्तः भूया गुशसदिशोर्द्रावितस्त्रे तेखाकुशश्रेयो नमोऽस्तु रुदेभ्यो जे दिविजे कामरिकमिकमः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीची दशोर्ध्वा तेभ्यो नमोऽस्तु ते नो वन्तु ते मिडयन्तु ते जन्तिखमो जसनो देशमे खानिजम्बे दद्मः नमोऽस्तु रुदेभ्यो जेन्तरिक्षे जे कां वातैकवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीची दशोर्ध्वा तेभ्यो नमोऽस्तु ते नो वन्तु ते नो मिडयन्तु ते जन्तिखमो नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां ये कामन्नविकवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीची दशोर्ध्वा तेभ्यो नमोऽस्तु ते नो वन्तु मिडयन्तु ते जन्तिखमो जसनो देशमे दद्मः। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवसमा भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों शिवो नाम शिश्वदितिस्ते पिता नमस्ते अस्तु मामायुगेनाद्याय स्मोकाय सुप्रजा यशुवीर्जाय विश्वानि देव सवितर्दूर्तानि यद्भद्रन्तन्नासु द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखद शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वेषां वा एष वेदानागुरसो यत्साम सर्वेषामेवैनामेतद्वेदानागुरसेनाभिषिञ्चति। ॐ शान्तिः शान्तिः शान्तिः।